श्रीबटुकभैरवस्तोत्रम् वन्दे बालं स्फटिकसदृशम् कुन्तलोल्लासिवक्त्रम् दिव्याकल्पैर्नवमणिमयैः किङ्किणीनूपुराढैः दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रं हस्ताब्जाभ्यां बटुकमनिशं शूलदण्डौ दधानम् भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् श्मशानवासी मांसाशी खरपराशी स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठातनुकविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभिरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रो ज्वलन्नेत्रस्त्री शिखी च त्रिलोकभृत् त्रिवृत्ततनयो डिम्बः शान्त शान्त जनप्रिय बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बर शौरिर्हरिणः पाण्डुलोचनः प्रशान्त शान्तिद शुद्ध शङ्कर प्रिय बान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधार षडाधार सर्पयुक्तः शिखी सखः भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतवान् द्रुम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा शुद्धनीलाञ्जन प्रख्यदेह मुण्डविभूषणः बलिभुङ्नाथो बालो बाल पराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधिकान्तः कामिनी वशकृद्वशी जगत् रक्षाकरोऽनन्तो मायामन्त्रौषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीव हि अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदम् ह्यैदं पठते स्तोत्रम् नामाष्टशतमुत्तमम् न तस्य दुरितं किञ्चिन्न च भूतभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानव क्वचित् पातकेभ्यो भयं नैव पठे स्तोत्रमत सुधी माया
आज भये तथा चौराग्निजे भये औत्पातिके भये चैव तथा दुःस्वप्नजे भये बन्धने च महाघोरे पठे स्तोत्रमनन्यधिः सर्वं प्रशममायाति भयं भैरव कीर्तनात् आवाहनं न जानामि विसर्जनं पूजा कर्म न जानामि क्षमस्व परमेश्वर मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर मया यत् पूजितं देव परिपूर्णं ततस्तु मे इति श्री बटुक भैरव स्तोत्रम्।